अथ 24 सर्गः। आश्रमम् प्रति याते तु खरे खरपराक्रमे तानेव उत्पातिकान् रामः सह भ्रात्रा ददर्शः। तानुत्पातान् महाघोरान् रामो दृष्ट्वात्यमर्षणः। प्रजानामहितान् दृष्ट्वा वाक्यम् लक्ष्मणमब्रवीत्। इमान् पश्य महाबाहो सर्वभूतापहारिणः। समुत्थितान् महोत्पातान् संहर्तुम् सर्वराक्षसान्। अमीरुधिरधारास्तु विसृजन्ते खरस्वनाः। व्योम्नि मेघानि वर्तन्ते परुषा गर्दभारुणाः। सधूमाश्च शराः सर्वे मम युद्धाभिनन्दिताः। रुक्मपृष्ठानि चापानि विचेष्टन्ते विचक्षणा। यादृशा इह कूजन्ति पक्षिणो वनचारिणः। अग्रतो नो भयम् प्राप्तम् संशयो जीवितस्य च। सम्प्रहारस्तु सुमहान् भविष्यति न संशयः। अयमाख्याति मे बाहुः स्फुरमाणो मुहुर्मुहुः। सन्निकर्षे तु नः शूरजयम् शत्रोः पराजयम्। सुप्रभम् च प्रसन्नम् च तव वक्त्रम् हि लक्ष्यते। उद्यतानाम् हि युद्धार्थम् येषाम् भवति लक्ष्मण। निष्प्रभम् वदनम् तेषाम् भवत्यायुः परीक्षयः। रक्षसाम् नर्दताम् घोरः श्रूयतेयम् महाध्वनिः। आहतानाम् च भैरीणाम् राक्षसैः क्रूरकर्मभिः। अनागतविधानम् तु कर्तव्यम् शुभमिच्छता। आपदम् शङ्कमानेन पुरुषेण विपश्चिता। तस्माद्गृहीत्वा वैदेहीम् शरपाणिर्धनुर्धरः। गुहामाश्रय शैलस्य दुर्गाम् पादपसङ्कुलाम्। प्रतिकूलितुमिच्छामि न हि वाक्यमिदम् त्वया। शापितो मम पादाभ्याम् गम्यताम् वत्समाचिरम्। त्वम् हि शूरश्च बलवान् हन्या एतान्न संशयः। स्वयम् निहन्तुमिच्छामि सर्वानेव निशाचरान्। एवमुक्तस्तु रामेण लक्ष्मणः सह सीतया। शरानादाय चापम् च गुहाम् दुर्गाम् समाश्रयत्। तस्मिन् प्रविष्टे तु गुहाम् लक्ष्मणे सह सीतया। हन्त निर्युक्तमित्युक्त्वा रामः कवचमाविशत्। स तेनाग्निनिकाशेन कवचेन विभूषितः। बभूव रामस्तिमिरे महानग्निरिवोत्थितः। स चापमुद्यम्य महच्छरानादाय वीर्यवान्। सम्बभूवास्थितस्तत्र ज्यास्वनैः पूरयन् दिशः। ततो देवाः स गन्धर्वाः सिद्धाश्च सहचारणैः। समेयुश्च महात्मानो युद्धदर्शनकाङ्क्षया। ऋषयश्च महात्मानो लोके ब्रह्मर्षिसत्तमाः। समेत्य सहितास्तेऽन्योन्यम् पुण्यकर्मणः। स्वस्तिगो ब्राह्मणानाम् च लोकानाम् चेति संस्थिताः। जयताम् राघवो युद्धे पौलस्त्यान् रजनीचरान्। चक्रहस्तो यथा युद्धे सर्वानसुरपुङ्गवान्। एवमुक्त्वा पुनः प्रोचुरालोक्य च परस्परम्। 14 सहस्राणि रक्षसाम् भीमकर्मणा। एकश्च रामो धर्मात्मा कथम् युद्धम् भविष्यति इति राजर्षयः सिद्धाः सगणाश्च द्विजर्षभाः। जातकौतूहलास्तस्थुर्विमानस्थाश्च देवताः। आविष्टम् तेजसा रामम् सङ्ग्रामशिरसि स्थितम्। दृष्ट्वा सर्वाणि भूतानि भयाद्विव्यथिरे तदा। रूपमप्रतिमम् तस्य रामस्याक्लिष्टकर्मणः। बभूव रूपम् क्रुद्धस्य रुद्रस्येव महात्मनः। इति सम्भाष्यमाणे तु देवगन्धर्वचारणैः। ततो गम्भीरनिह्रादम् घोरचर्मायुधध्वजम् अनीकम् यातु धानानाम् समन्तात् प्रत्यपद्यत। वीरालापान् विसृजतामन्योन्यमभिगच्छताम्। चापानि विस्फारयताम् जृम्भताम् चाप्यभीक्ष्णशः। विप्रघुष्टस्वनानाम् च दुन्दुभींश्चापि निघ्नताम्। तेषाम् सुतुमुलः शब्दः पूरयामास तद्वनम्। तेन शब्देन वित्रस्ताश्वापदावनचारिणः। दुद्रुवुर्यत्र निःशब्दम् पृष्ठतो नावलोकयन्।
तच्चानीकम् महावेगम् रामम् समनुवर्तत धृतनानाप्रहरणम् गम्भीरम् सागरोपमम् रामोऽपि चारयंश्चक्षुः सर्वतोरणपण्डितः ददर्श खरसैन्यम् तद्युद्धायाभिमुखो गतः वितत्य च धनुर्भीमम् तूण्याश्चोद्धृत्य सायकान् क्रोधमाहारयत्तीव्रम् वधार्थम् सर्वरक्षसाम् दुष्प्रेक्ष्यश्चाभवत्क्रुद्धो युगान्ताग्निरिवज्ज्वलन् तम् दृष्ट्वा तेजसाविष्टम् प्राव्यथन् वनदेवताः तस्य रुष्टस्य रूपम् तु रामस्य ददृशे तदा रक्षस्येव क्रतुम् हन्तुमुद्यतस्य पिनाकिनः तत्कार्मुकैराभरणैरथैश्च तद्वर्मभिश्चाग्निसमानवर्णैः बभूव सैन्यम् विशिताशनानाम् सूर्योदये नीलमिवाभ्रजालम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 24 सर्गः।